ओम रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। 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 रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि
तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। रघुपुत्राय विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। पुत्राय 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 विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। विद्महे श्वेतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्। विद्महे
स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात् विद्महे स्वीतवाहनाय धीमहि तन्नो शुक्रः प्रचोदयात्